अस्य श्रियासनमहामन्त्रस्य पृथिव्याः मेरुपृष्ठा ऋषिः सुतलं छन्दः कूर्मो देवता आसने विनियोगः। पृथ्वी त्वया धृता लोकदेवित्वं विष्णुना धृता त्वच्च धारय मां देवे पवित्रं कुरु चासनम्। मूलेन संवेक्ष्य अस्त्रेण सम्प्रोक्ष्य कवचेनाभ्यक्ष्य कूर्मयन्त्रं विलेखेत् यथा षट्कोणं विलेखे धादो मके ह्रीङ्कारमेव च पृष्ठे मन्मथबीजं स्वाक्षुत्केष्णेषु तारकम् अष्टपत्रे स्पष्टवर्गान् कूर्मचक्रमिदं स्मृतम्। विष्णुशक्ति समुत्पन्ने शङ्खवर्णे महीतले अनेकरत्नसम्पन्ने श्रीभूदेवी नमोऽस्तुते। ओं नमो भगवते कुंकूर्माय धराधर धुरंधराय नमः। ओं नमो भगवते कुंकूर्माय धराधर धुरंधराय नमः। अनंतासनाय नमः, योगासनाय नमः, वीरासनाय नमः, शरासनाय नमः। ओं ऐं ह्रीं श्रीं ऐं क्लीं सौः श्रीं वं ह्रीं आधारशक्ति कमलाय नमः। ओं ऐं ह्रीं श्रीं ऐं क्लीं सौः रक्तद्वादशशक्तियुक्ताय दीपनाथाय नमः। जम्बुद्वीपनाथाय नमः इति भूमौ पुष्पाञ्जलिं विकिरेत्। कुशान् वै व्याघ्रचर्माणि वस्त्राणि च यथाक्रमं सम्प्रोक्ष्य च समस्तीर्य स्वस्तिकाध्यासनं भवेत्। इत्यासनान्यस्तीर्योपविश्य आसनस्य वह्न्यादि कोणेषु प्रादक्षिण्येन वह्निकोणे ओं गं गणपतये नमः। नैऋत्याम् ओं सं सरस्वत्यै नमः। वायुव्यम् ओं दुं दुर्गायै नमः। ईशान्यम् क्षं क्षेत्रपतये नमः इति सम्पूज्य ओं श्री महागणाधिपतये नमः। श्री गुरुभ्यो नमः। हरिः ओं। शुचिः अपवित्रः पवित्रो वा सर्वावस्थङ्गतोऽपि वा स्मरेत पुण्डरीकाक्षं स वा ह्यभ्यन्तरः शुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं। प्रियङ्गुकल्दिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दामृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं।
पलाशपुष्पसङ्काशं तारकग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्थं च हिरण्ययेन सविता रथेन देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतं येषामीशे पशुपतिः पशूनां चतुष्पदामुता च द्विपदाम् निष्क्रीतोऽयं यज्ञयं भागमेतुरायस्फोषा याजमानस्य न सन्तो। ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। ॐ आप्यायस्वा समेतु ते विश्वतः सोमवृष्टियं भवावाजस्य संगदे अप्सु मे सोमो अब्रवीधन्तर्विश्वानि भेषजा अग्निच्च विश्वशम्भुवामापच्छ विश्वभेषजीः गौरीमिमाय सलिलानि तच्छत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् ॐ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः। ॐ अग्निर्मूर्धदिवः ककुत्पतिः पृथिव्या आयम् आपागं प्रेतागं से जन्वते स्योना पृथिवे भवान् वृक्षरनिवेशने यच्छान्नः सर्वसप्रदः क्षेत्रस्य पतिना वयगं हितेनेव जयामसे गामस्वं पोषयत् नास्वनो मृडाति दृश्ये। ॐ अधिदेवता प्रत्यधिदेवता सहिताय अंगारकाय नमः। ॐ उद्युध्य स्वाग्ने प्रतिजागृहेण मिष्टापूर्ते सगं सृजे धाम यज्ञो मयच्छे पुनः कृण्वघ स्वापितरं युवानमन्वातागुं सीत्थये तन्तुमेतम् इदं विष्णुर्विश्वचक्रमे त्रेधा निदधे प्रथम समूढमस्य पाकं सुरे विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो सृष्टे स्तो विष्णो सूर्यसि विष्णोर्भ्रमसि वैष्णवमसि विष्णवेत्वा। ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः। ॐ बृहस्पते अधियद्धर्यो अर्हद्युमित्विभाति कृतमध्यनेषु यद्धीदयच्च वस्तरवसर्त प्रजात तदस्मासु द्रविणान् देहि चित्रम् इन्द्रमरुत्वैः पाहि सोमं यथा स्यार्याते अपिबस्सु तस्य तव प्रणीते तव सूरशर्माह्नावि वासन्ते कवयस्सु यज्ञाम् ब्रह्मजज्ञानं प्रथमं पुरस्ताधित्विमतस्वरचोवेन आवह सबुद्धिया उपमास्य विष्णास्तच्छयोनिमसत्तच्छ विवह। ॐ अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः। ॐ प्रवक्राय भानवे भरध्वं हव्यं मतिं जाघ्नये सुपोतं यो दैवानि मानुषा जनूगंशे अन्तर्विश्वानि विद्वना जगाते इन्द्राणि मासु नारिषु सुपत् नीमहामस्रवं नह्यास्य अपरच्छनजरसा मर्ते पतिः इन्द्रं वो विश्वतस्परे हवामहे जनेभ्यः अस्माकमस्तु केवलः। ॐ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः। ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शम्योरभिस्रवन्तु नः प्रजापतेन त्वदेतान्यान्यो विश्वजातानि परिता बभूव यच्छामास्ते जुहोमस्तन्नो अस्तु वयगस्वाम पतयोरयीणाम् इमं यमं प्रस्तरामाहि सीधाद्घिरोभिः पितृभिः संविधानः आत्वा मन्त्राः कविशस्तापवहन्येन राजन् हविषामादयस्व। ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैच्छराय नमः। ॐ खया नक्षत्र भूव धूते सदा व्रतः सभा सखा खया शिचिष्ठया व्रता आयज्ञोः
प्रश्नेरक्रमेध सनिनान्मतरं पुनः पितरच्य प्रयन्सुवाह यत्ते देवे निरृतिरा बबन्धदाम ग्रेवास्वविचर्यं विचत्यम् इदन्ते तद्दृश्याम्या ईशो नामध्या दधा जीवः पितुमध्यप्रमुक्तः ओम अधिदेवता प्रत्यधिदेवता सहिताय राहवे नमः। ओम केतुगृह्णवन्न केतवे पेशो मर्या पेशसे समुषद्भिर्जायताः ब्रह्मा देवेन पदवीः कवीनामृषिर्विप्राणं महिषो मृगाणाम् स्योनो गृध्राणाग्स्वधीतिर्वाणानाघं सोमः पवित्रमथ्येतिरेभन् सचित्रचित्रं चितयन् तमस्मे चित्रशत्रचित्रतमं वयोधामं चन्द्रं रयिं पुरुवीरं बृहन्तं चन्द्राभिर्गृह्णते युवस्व आदित्यादिनवग्रहदेवताभ्यो नमः। ओम शांति शांति शांति। ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अदोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम विपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः। ओम भूः ओम भूः ओम भुवः ओगं सुवः ओमहः ओम जनः ओम तपः ओगं सत्यं दस्तवितरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरोम्। ओम जयध्वने मंत्रमातः स्वाहा घंटदेवताभ्यो नमः। सकलोपचार पूजार्धक्षतान् समर्पयामि। अगमार्धान्तो देवानं गमनार्थं तु रक्षसां गुरुघण्टारावं तत्र देवताह्वानलाञ्छनम् इति घण्टानादं कृत्वा अपसर्पन्तो ये भूता भूमिसंस्थिताः ये भूता विघ्नकर्तारस्ते गच्छन्तु शिवाग्नया उत्तिष्ठन्तो भूतपिशाचाः एते भूमिबारकाः एतेषाम् अविरोधन ब्रह्मकर्म समारभे। स्वामिनो दक्षिणवामे दीपस्थापनमाचरेत्। वृतादीपो दक्षिणे स्यात् तैलदीपस्तु वामतः चितवतीतो। चितवतीतो दक्षे वामेषु रक्तवर्णिघः साधारं स्थापये दीपम् अन्यथा शुभं भवेत्। स्वामिनो वाम दक्षिणपार्श्वयो मत्स्यमुद्रा मुद्रया बिन्दुत्रिकोणवृत्तचित्रस्रात्रं यन्त्रं विलिख्य अभ्यर्च्याधारं संस्थाप्य देव्याः दक्षिणपार्श्वे कृता दीपः वामे तु तैलदीपः
ज्योतिष्मदेमिति मन्त्रेण वर्तिं निक्षिप्य उद्दीप्यस्य जातवेदभगं भग्नं निर्वृतममापसो गच्छ मह्यामावः येवनं च दिशो दश इति दीपमुज्ज्वाल्य तमिति मन्त्रेण दीपशिखां सृष्टा अग्नेर्दश कलानावाह्य ॐ ऐं क्लीं सौः अस्त्राय वटु इति मन्त्रेण पूजयेत्। ॐ घोराय घोरतमाय महारौद्राय वीरभद्राय ज्वालामालिने सर्वदुष्टोपसंहार्त्रे हं फट् स्वाहा। ॐ ऐं ह्रीं श्री महादेवतेजोवच्च मोघप्रभामालिने ऐं विच्छे क्लीं क्लिन्ने नमः। ये हि देवदुर्गे मम सौभाग्यं कुरु कुरु स्वाहा इति मन्त्रेणाभिमन्त्र्य ज्योतिस्वरूप श्रीयाञ्जनेयाय नमः इत्युपचारान् समर्प्य सुदर्शनेन रक्षेत्। भो देवदेवरूपस्यं कर्मसाक्ष्यः विघ्नकृत यावत् त्वं पूजयिष्यामि तावत् प्रज्वलासु स्थिर ज्वालामाल परिवृतं वह्निमण्डलमध्यगं ध्यायेत्कलदशायुतं शक्तिधारणमीश्वरीं देवस्तं ब्रह्मरूपोऽसि ज्योतिषं प्रभुरवयः। सौभाग्यं देहि पुत्राञ्च सर्वान् कामाञ्च देहि मे। दीपं ज्योति परब्रह्मदीपं सर्वतमोपहं दीपेन साध्यते सर्वं मर्चादीपं नमोऽस्तु ते नमस्कृत्य। मम उपात समस्त दुर्तक्षय द्वारा श्री परमेश्वर मुद्यस्य श्री परमेश्वर प्रीत्यर्थम शुभे शोभन महत्य श्री महाविष्णुराज्ञाय प्रवर्तमानस्य अद्य ब्रह्मणः श्वेतवराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिण दिग्भागे श्रीशैलस्य वायव्य प्रदेशे कृष्णा गोदावरी मध्यप्रदेशे श्री स्वयंभूदासाञ्जनेय स्वामी देवता देवालय सन्निधौ अस्मिन् वर्तमान व्यवहारिक चान्द्रमानेन श्री क्रोधिनाम संवत्सरे दक्षिणायन पुण्यकाले वर्ष ऋतौ भाद्रपदमासे शुक्लपक्षे नवमी तिथौ बृहस्पतिवासरे मूला नक्षत्रे आयुष्मान योगे कौलव बालवकरणे एवं विशेषण विशिष्टायां सुबुधितौ श्रीमान् काश्यपस गोत्रस्य वीरवेंकट हनुमत्प्रसाद शर्मा नामधेयस्य धर्मपत्नी नागलक्ष्मी नामधेयस्य पुत्रिकानामेनामहिता नाम्नीं यजमानस्य काकर्ल गोत्रोद्भवस्य वेंकटरमणारेड्डी नामधेयस्य सा कुटुंबानां राज्याधिकार उन्नत श्रेणी पदवी सिद्ध्यर्थम अखंड ऐश्वर्याभिवृद्ध्यर्थम मुदनोळ गोत्रोद्भवस्य रामकृष्ण नामधेयस्य धर्मपत्नी नागवाणी नामधेयस्य शीघ्र पुत्र संतान सिद्ध्यर्थम अखंड आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम हरितस गोत्रोद्भवस्य कल्याण नामधेयस्य अपर्णा नामधेयस्य रमा नामधेयस्य दिया नामधेयस्य अदिति नामधेयस्य मुद्रपाल गोत्रोद्भवस्य नरसिंहारेड्डी नामधेयस्य नरसम्मा नामधेयस्य गिरिधर रेड्डी नामधेयस्य रजिता नामधेयस्य श्रीकांत रेड्डी नामधेयस्य सह कुटुंबानां सह समाजानां क्षेम स्थैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम सोम गोत्रोद्भवस्य
तरुणनामधेयस्य उमानामधेयस्य गीतन्नामधेयस्य सह कुटुम्बानां सह समाजानां क्षेमस्थैर्य विजयाभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं रायपालगोत्रोद्भवस्य यशवन्तनामधेयस्य निवेदितानामधेयस्य इशितानामधेयस्य यशवंत उद्योगार्थम उन्नत पदवी सिद्ध्यर्थम वज्राल गोत्रोद्भवस्य वेंकटेश्वरलो नामधेयस्य इंदुकुमारी नामधेयस्य सह कुटुंबानां क्षेम स्थैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम शीघ्र गृह प्राप्त्यर्थम कन्वस गोत्रोद्भवस्य राजेश नामधेयस्य लक्ष्मी गायत्री नामधेयस्य भावना नामधेयस्य विशालादित्य नामधेयस्य सह कुटुंबानां विशालादित्य आरोग्य सिद्ध्यर्थम सह समाजनं क्षेम स्थैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम श्रीवत्सस गोत्रोद्भवस्य प्रकाश नामधेयस्य धर्मवती मंजुला नामधेयस्य पुत्रिकानां कमलात्मिका नामधेयस्य सह कुटुंबानां सह समाजानां क्षेम स्थैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम प्रकाश नामधेयस्य मनोवांछित फल सिद्ध्यर्थम दैवपीठं शीघ्र निर्माणं निर्विघ्नेन शीघ्र निर्माणं सिद्ध्यर्थम अडवी पसुपु गोत्रोद्भवस्य नरसिंहारेड्डी नामधेयस्य जयम्म नामधेयस्य जेवनी नामधेयस्य वर्णी नामधेयस्य सह कुटुंबानां जेवनी नामस्य शीघ्र विवाह सिद्ध्यर्थम मुदनोळ गोत्रोद्भव सूर्यवंश नामधेयस्य सूर्यवंश गोत्रोद्भवस्य रामस्वामी नामधेयस्य भारतम्मा नामधेयस्य गणेश नामधेयस्य सह कुटुंबानां सह समाजनं क्षेम स्थैर्य विजय अभय आरोग्य ऐश्वर्याभिवृद्ध्यर्थम गणेश नामधेयस्य शीघ्र कल्याण सिद्ध विवाह प्राप्त्यर्थम श्रीलकुलगोत्रोद्भवस्य मधुसूदनराव नामधेयस्य माधवी नामधेयस्य प्रणीत नामधेयस्य विशाल नामधेयस्य सह कुटुंबानां सह समाजानं क्षेम स्थैर्य विजय अभय आरोग्य ऐश्वर्याभिवृद्ध्यर्थम कौशिकस गोत्रोद्भवस्य वेंकटरमणा नामधेयस्य राजराजेश्वरी नामधेयस्य नागसाई नामधेयस्य अखिल नामधेयस्य सह कुटुंबानां सह समाजानं क्षेम स्थैर्य विजय अभय आरोग्य ऐश्वर्याभिवृद्ध्यर्थम धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम वेंकटरमणा नामधेयस्य शीघ्र नष्टद्रव्य सिद्ध्यर्थम नष्टद्रव्य नष्टद्रव्य सिद्ध्यर्थम मुदनोळ गोत्रोद्भवस्य प्रसादराव नामधेयस्य प्रमीला नामधेयस्य उदयकिरण नामधेयस्य स्वप्ना नामधेयस्य सह कुटुंबानां सह समाजानां क्षेम स्थैर्य विजय अभय आरोग्य ऐश्वर्याभिवृद्ध्यर्थम धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम शीघ्र नष्टद्रव्य पुनः सिद्ध्यर्थम श्रीवत्सस गोत्रोद्भवस्य सूर्यनारायण नामधेयस्य शैलजा नामधेयस्य पूजिता नामधेयस्य साई दिवाकर नामधेयस्य सह कुटुंबानां सह समाजानां क्षेम स्थैर्य विजय अभय आरोग्य ऐश्वर्याभिवृद्ध्यर्थम साई दिवाकर नामधेयस्य शीघ्र उद्योग प्राप्त्यर्थम राजनाल गोत्रोद्भवस्य वेंकटरमणय्य नामधेयस्य प्रमीला नामधेयस्य श्रीचरण नामधेयस्य वेंकट नीतीश नामधेयस्य सह कुटुंबानां सह समाजानां क्षेम स्थैर्य विजय अभय आरोग्य ऐश्वर्याभिवृद्ध्यर्थम कौशिकस गोत्रोद्भवस्य हरिरामकृष्ण नामधेयस्य
प्रभाकरनामधेयस्य शैलजानामधेयस्य सह कुटुम्बानां सह समाजानां क्षेम स्थैर्य विजयाभयारोग्यैश्वर्याभिवृद्ध्यर्थम् नष्टद्रव्य पुनः सिद्ध्यर्थम् कौंडिन्यस्य गोत्रोद्भवस्य राघवेन्द्रनामधेयस्य कुसुमानामधेयस्य लक्ष्मीजाह्नवीनामधेयस्य सा कुटुम्बानां क्षेमस्थैर्यविजयाभयारोग्यैश्वर्याभिवृद्ध्यर्थं पुत्रिकानां लक्ष्मीजाह्नवी नाम्नीं शीघ्र वाक्कुसिद्ध्यर्थं गुरजारगोत्रोद्भवस्य कोलाप्रशान्तनामधेयस्य भाग्यलक्ष्मीनामधेयस्य शिवानामधेयस्य शिवानीनामधेयस्य शीघ्र संपूर्ण ऐश्वर्याभिवृद्ध्यर्थं सिद्ध्यर्थं कौंडिन्यस्य गोत्रोद्भवस्य श्रीनिवासमूर्तीनामधेयस्य लक्ष्मीनामधेयस्य सा समाजनं क्षेमस्थैर्यविजयाभयारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं पुत्रिकानां रञ्जनी नामधेयस्य शीघ्र उद्योगसिद्ध्यर्थं पुत्रिकानां श्रीहर्षिता नामधेयस्य सह कुटुम्बानां सह समाजानां क्षेमस्थैर्यविजयाभयारोग्यैश्वर्याभिवृद्ध्यर्थं कौंडिन्यस्य गोत्रोद्भवस्य सुधीर्कुमारनामधेयस्य शैलजानामधेयस्य रवितेजनामधेयस्य सह कुटुम्बानां सह समाजानां क्षेमस्थैर्यविजयाभयारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं श्रीवत्सस्य गोत्रोद्भवस्य तोण्डपि श्रीकान्तनामधेयस्य सह समाजानां क्षेमस्थैर्यविजयाभयारोग्यैश्वर्याभिवृद्ध्यर्थं व्यापारवृद्ध्यर्थं निर्विघ्न शीघ्र ऐश्वर्याभिवृद्ध्यर्थं श्रीवत्सस्य गोत्रोद्भवस्य नूतनपाट तरुण रामनामधेयस्य शीघ्र कल्याण सिद्ध प्राप्त्यर्थम अखंड उन्नत उद्योग पदवी सिद्ध्यर्थम अखंड ऐश्वर्याभिवृद्ध्यर्थं सह समाजानां क्षेम स्थैर्य विजयाभयारोग्य ऐश्वर्याभिवृद्ध्यर्थं श्रीवत्सस्य गोत्रोद्भवस्य पोचुकूचि शिवराम नामधेयस्य धर्मपत्नी दुर्गा मल्लेश्वरी नामधेयस्य पुत्रिकानां शीघ्र विवाह सिद्ध्यर्थं स समाजानां क्षेम स्थैर्य विजयाभयारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थ सिद्ध्यर्थं यदा घ्राणं यथा मिलितोपचारय श्रीहनुमद्देवता पूजां करिष्ये तदाधौ निर्विघ्नेन श्रीमहागणाधिपति पूजां करिष्ये तदङ्गकलशाराधनं करिष्ये। कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रिताः ततः कलशाराधनं करिष्ये कलशं गन्धपुष्पाक्षतैरभ्यर्च्य कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रिताः मूले तत्र स्थितो ब्रह्म मध्ये मातृगणाः स्मृताः कुक्षौ तु सागर सर्वे सप्तदीपा वसुन्धरा ऋग्वेदो धाय यजुर्वेदः सामवेदो अथर्वणः
अंगै च सहिता सर्वे कलशां समाश्रिताः अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु देवपूजार्थं दुरितक्षयकारकाः कलशे दशकलात्मने वह्निमण्डलमावाह्यामि मध्ये द्वादशकलात्मने सूर्यमण्डलमावाह्यामि आधारे षोडशकलात्मने चन्द्रमण्डलमावाह्यामि गंगे च यमुने कृष्णा गोदावरी सरस्वती नर्मदे सिन्धु कावेर्यो जलेऽस्मिन् सन्निधं कुरु प्रणवेन दशवारानाभिमन्त्र्य गायत्रीं त्रिवारं जपेतो ओम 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 भूर्भुवस्सवः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम भूर्भुवस्सवः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्वं तत्तेन प्रचोदयात् कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवं आत्मानं च सम्प्रोक्ष्य श्रीगुरुभ्यो नमः हरिः ओम आयं मुहूर्तस्तु सुमुहूर्तकाले सूर्यदेनां नवानां ग्रहाणाम् अनुकूलफलसिद्धिरस्तु यस्येवो नामरूपाभ्यां या देवी सर्वमङ्गलतयो संस्मरणात् पुंसां सर्वतो जयमङ्गलं शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मी भतते गृहीकुं स्मरामि यत्र योगेश्वरः कृष्ण यत्रोपार्थो धनुर्धरः तत्र सूर्यो भूतिर्ध्रुवानि तिर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्त्येषां मङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषं जयस्तेषं कुतस्तेषं पराभवः येषाम् इन्दिवरस्यां हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते अभीप्सितार्थसिद्ध्यर्थं सिद्ध्यर्थं पूजितयस्सरैरपि सर्वविघ्नहरस्तस्मै श्रीगणाधिपतये नमः श्रीलक्ष्मीनारायणाभ्यां नमः श्री उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः शचे पुरन्दराभ्यां नमः अरुन्धते वसिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः श्री राधाकृष्णाभ्यां नमः समस्त सद्गुरुदेवताभ्यो नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमः अविघ्नमस्तु ओम गणानां गणपतिं महामहे कविं कवीनामुपस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नेदभिषेदसाधनम् ध्यायेद्गजाननं देवं सप्तकाञ्चनसन्निभो चतुर्भुजं महाकायं सर्वाभरणभूषितम् ओम श्री महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि अत्रागत्य जगद्भञ्ज सररातेश्वरनाथनाथ सर्वज्ञगौं गौरी गर्भसमुद्भव ओम श्री महागणाधिपतये नमः आवाहयामि मौक्तिकैः पुष्परागैश्च नानारत्नैर्राजितम् रत्नसिंहासनं चारुप्रीत्यर्थं प्रतिगृह्यतां श्रीमहागणाधिपतये नमः रत्नसिंहासनं समर्पयामि स्वामी आसीनोरंడి स्वामी तम हस्तं इव्वंడి अर्घ्यं पोस्ता गौरी पुत्र नमस्तेस्तु शंकर प्रियनंदन ग्रहाणार्घ्यं मया दत्तं गन्धपुष्पाक्षतैर्युतं श्रीमहागणाधिपतये नमः अर्घ्यं समर्पयामि
స్వామి పాదాలు పన్నీలో పెట్టండి. గజవక్త్ర నమస్తేస్తు సర్వాభీష్టప్రదాయక భక్త్యాపాధ్యం మయా దత్తం గృహాణాద్విరదానన శ్రీ మహాగణాధిపతయే నమః. పాదయోపాధ్యం సమర్పయామి. స్వామి ఆచమనం. అనాథనాథ సర్వజ్ఞగీర్వాణవరపూజిత గృహాణాచమనం దేవతుభ్యం దత్తం మయా ప్రభో. ఓం శ్రీ మహాగణాధిపతయే నమః. ఆచమనీయం సమర్పయామి. స్వామి మధుపర్కం దాహానికి తీసుకోండి. దధిక్షేర సమాయుక్తం మధ్వాజ్యేన సమన్వితం మధువర్కం గృహాణేదం గజవక్త్ర నమోస్తుతే. శ్రీ మహాగణాధిపతయే నమః. మధువర్కం సమర్పయామి. స్వామి ఉదక స్నానం. గంగాది సర్వతీర్థేభ్యః అహరతైరమలైర్జలైః స్నానం కురిష్య భగవాన్ ఉమాపుత్ర నమోస్తుతే. ఓం ఆపోహిష్ణో మయో భువస్థానభూర్జే దదాతన. ఓం మహేరణాయ చక్షసే యో వస్యవతమోరసస్తస్య భాజయతే హనః. ఉచతేరవ మాతరస్తస్మారంగమామవః యస్య క్షయాయ జన్మద. ఓం ఆపో జనయదాచనః. ఓం శ్రీ మహాగణాధిపతయే నమః. శుద్ధోదక స్నానం సమర్పయామి. రక్తవస్త్రద్వయం చారుదేవయోగ్యం చ మంగళం శుభప్రదం. గృహాణత్వం లంబోధరా హరాత్మజ. శ్రీ మహాగణాధిపతయే నమః. వస్త్రయుగ్మం సమర్పయామి. స్వామి ప్రయాణం చేసి వచ్చారు. యజ్ఞోపవీతం మార్చుకుంటారుగా. రాజతం బ్రహ్మసూత్రం చ కాంచనం చోత్తరీకం గృహాణ సర్వధర్మఘ్న. భక్తానామిష్టదాయక శ్రీ మహాగణాధిపతయే నమః. ఉపవేతం సమర్ప